श्रीगणेशनामाष्टकं श्रीविष्णुरुवाच गणेशमेकदन्तं चाहेरम्बं विघ्ननायकं लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजं नामाष्टार्धं च पुत्रस्य शृणु मातार्हरप्रिये स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं ज्ञानार्थवाचको गश्चानश्च निर्वाणवाचकः तयोरीशं परं ब्रह्मा गणेशं प्रणमाम्यहम् एकशब्दः प्रधानार्थो दन्तस्य बलवाचकः बलं प्रधानं सर्वस्मादेकदन्तं नमाम्यहं दीनार्धवाचको हेश्चारम्भः पालकवाचकः दीनानां परिपालकं हेरम्बं प्रणमाम्यहं विपत्तिवाचको विज्ञो नायकः खण्डनार्दकः विपत्खण्डनकारकं नमामि विघ्ननायकं विष्णुदत्तैश्च नैवेद्यैर्यस्य लम्बोदरं पुरा पित्रा दत्तैश्च विविधैर्वन्दे लम्बोदरं शतं शूर्पाकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहं विष्णुप्रसादपुष्पं च यन्मूर्ध्नि मुनिदत्तकं तं गजेन्द्रवक्त्रयुक्तं गजवक्त्रं नमाम्यहं गुहस्याग्रे च जातो यमाविर्भूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम् एतन्नामाष्टकं स्तोत्रं नानार्थसंयुतं शुभं त्रिसंयम्यः पठेत् नित्यं स सुखी सर्वतो जयी ततो विघ्नाः पलायन्ते पैनतेयाद्यधोरगाः गणेश्वरप्रसादेन महाज्ञानी भवेत् ध्रुवम् पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां श्रियं महाजडः कवीन्द्रस्य विद्यावांश भवेत् ध्रुवम् इति श्रीब्रह्मवैवर्ते गणपतिखण्डे विष्णुपदिष्टं श्रीगणेशनामाष्टकं सम्पूर्णम्।